नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं पञ्चपञ्चाशः सर्गः। सीताविलोपनोद्यमः। सन्दिश्य राक्षसान् घोरान् रावणोष्टौ महाबलान् आत्मानं बुद्धिवैक्लव्यान् कृतकृत्यममन्यत। सचिन्तयानो वैदेहीं कामबाणप्रपीडितः प्रविवेश गृहं रम्यं सीतां द्रष्टुमभिध्वरन्। सप्रविश्यतु तद्वेश्म रावणो राक्षसाधिपः अपश्यत् राक्षसी मध्ये सीतां शोकपरायणाम् अश्रुपूर्णमुखीं दीनां शोकभाराभिपीडितां वायुवेगैरिवाक्रान्तां मज्जन्तीं नावमर्णवे मृगयूथपरिभ्रष्टां मृगीं स्वभिरिवापृताम् अधो मुखमुखीं सीताम् अभ्येत्य च निशाचरः तां तु शोकपरां दीनाम् अवशां राक्षसाधिपः सबला दर्शयामास गृहं देवगृहोपमं हर्म्यप्रसादसम्पादं स्त्रीसहस्रनिषेवितं नानापक्षिगणैर्जुष्टं नानारत्नसमन्वितं दान्तकैस्तापनीयै च स्फाटिकैराजतैरपि वज्रवैडूर्यचित्रैश्च स्तम्भैर्दृष्टिमनोहरैः दिव्यदुन्दुभिनिर्ह्रादं तप्तकाञ्चनतोरणं सोपानं काञ्चनं चित्रम् आरुरोहतया सह दान्तकाराजता चैव गवाक्षा प्रियदर्शनाः हेमजालावृताच्चासन् तत्र प्रासादपङ्क्तयः सुधामणिविचित्राणि भूमिभागानि सर्वशः दशग्रीवस्वभवने प्रादर्शयत मैथिलीं दीर्घिका पुष्करिण्यश्च नानावृक्षसमन्विताः रावणो दर्शयामास सीतां शोकपरायणां दर्शयित्वा तु वैदेह्याः कृष्णं तद्भवनोत्तमम् उवाच वाक्यं पापात्मा सीतां लोभितुमिच्छयां दशराक्षसकोट्यश्च 22 तेषां प्रभुरहं सीते सर्वेषां भीमकर्मणां वर्जयित्वा जरावृद्धान् बालां च रजनीचरान् सहस्रमेकमेकस्य मम कार्यपुरस्सरं यदिदं राजतन्त्रं मे त्वयि सर्वं प्रतिष्ठितं जीवितं च विशालाक्षि त्वं मे प्राणैर्गरीयसि बहूनां स्त्रीसहस्राणां मम योऽसौ परिग्रहः तासां त्वमीश्वरी सीते मम भार्या भव प्रिये साधु किं तेन्यथा बुद्ध्या रोचयस्व वचो मम भजस्व माभितप्तस्य प्रसादं कर्तुमर्हसि परिक्षिप्ता समुद्रेण लङ्केयं शतयोजना नेयं दर्शयितुं शक्या सेन्त्रैरभिसुरासुरैः न देवेषु न यक्षेषु न गन्धर्वेषु नर्षिषु अहं पश्यामि लोकेषु यो मे वीर्यसमो भवेत् राज्यभ्रष्टेन दीनेन तापसेन पदातिना किं करिष्यसि रामेण मानुषेणाल्पतेजसा भजस्व सीते मामेव भर्ताहं सदृशस्तव यौवनं ह्यध्रुवं वीरु रमस्वेह मया सह दर्शने मा कृता बुद्धिं राघवस्य वरानने कास्य शक्तिरिहा गन्तुम् अपि सीते मनोरथैः न शक्यो वायुराकाशे
पाशैर्बन्तुं महाजवः दीप्यमानस्य चाभ्यग्नेः ग्रहीतुं विमलाशिकां त्रयाणामपि लोकानां न तं पश्यामि शोभने विक्रमेण नयेत्यस्त्वं मद्बाहुपरिपालितां लङ्कायां सुमहद्राज्यम् इतं त्वम् अनुपालय त्वत्प्रेष्या मद्विदाश्चैव देवाच्चाभिचराचराः अभिषेकोदकक्लिन्नां तुष्टा च रमयस्व मां दुष्कृतं यत्पुरा कर्म वनवासेन तद्गतं यच्चते सुकृतो धर्मः तस्येह फलमाप्नुहि इह माल्यानि सर्वाणि दिव्यगन्धानि मैथिली भूषणानि च मुख्यानि सेवस्व च मया सह पुष्पकं नाम शुश्रोणि भ्रातुर्वैश्रवणस्य मे विमानं सूर्यसङ्काशं तरसा निर्जितं मया विशालं रमणीयं च तद्विमानं मनोजवं तत्र सीते मया सार्धं विहरस्व यथा सुखं वदनं पद्मसङ्काशं विमलं चारुदर्शनं शोकार्तं तु वरारोहे न भ्राजति वरानने एवं वदति तस्मिन् सा वस्त्रान्तेन वराङ्गना पितायेन्दुनिभं सीता मुखम् अश्रूण्यवर्तयन् ध्यायन्तीं तामिवास्वस्थां दीनां चिन्ताहतप्रभाम् उवाच वचनं पापः रावणो राक्षसेश्वरः अलं व्रीडेन वैदेही धर्मलोपकृतेन च आर्षोऽयं दैवनिष्यन्तः यस्त्वामभिगमिष्यति एतौ पादौ मया स्निग्धौ शिरोभिः परिपीडितौ प्रसादं कुरु मे क्षिप्रं वश्यो दासोऽहमस्मि ते इमा शून्या मया वाचक शुष्यमानेन भाषिताः न चापि रावणः काञ्चित् मूर्ध्ना स्त्रीं प्रणमेतः एवमुक्त्वा दशग्रीवः मैथिलीं जनकात्मजां कृतान्तवशमापन्नः ममेयमिति मन्यते। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सीताविलोपनोद्यमो नाम पञ्चपञ्चाशः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।